श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। प्रपद्येतं गिरिं प्रायः श्रीनिवासानुकम्पया इक्षुसारश्रवणव यन्मूर्त्या शर्करायितं विगाहे तीर्थबहुलां शीतलां गुरुसन्ततिं श्रीनिवास दयां बोधि परिवाह परम्परा कृतिनः कमलावास कारुण्यैः कान्तिनो भजे दत्ते यत्सूक्तिरूपेण त्रिवेदी सर्वयोग्यता पराशरमुखान् वन्दे भगीरथनये स्थिताने कमलाकान्त कारुण्य गङ्गाप्लावितमद्विधाने अशेषविघ्नशमनम् अनीकेश्वरमाश्रये श्रीमतः करुणाम्भोधौ शिक्षा स्रोत इवोत्थितम्। समस्तजननीं वन्दे चैतन्यस्तन्यदायिनीं श्रेयसीं श्रीनिवासस्य करुणामिव रूपिणीं वन्दे वृषगिरीशस्य महिषीं विश्वधारिणीं तत्कृपा प्रतिघातानां क्षमया वारणौ यया निशामयतु मां नीला यद्भोगपटलैर्ध्रुवौ भावितौ श्रीनिवासस्य भक्तदोषेष्वदर्शनौ कमप्यनवधिं वन्दे करुणावरुणालयं वृषशैलतटस्थानां स्वयं व्यक्तिमुपागतम् अकिञ्चननिधिं सूतिम् अपवर्गत्रिवर्गयोः अञ्जनाद्रीश्वरदया अभीष्टौमि निरञ्जना। अनुचरशक्त्यादिगुणाम् अग्रेसर बोधविरचिता लोकां स्वाधीनवृषगिरीशां स्वयं प्रभूतां प्रमाणयामि दया अभिनिखिललोकसुचरितमुष्टिन्दय दुरितमूर्च्छनाजुष्टम् सञ्जीवयतु दये माम् अञ्जनगिरिनाथ रञ्जनी भवती भगवती दये भवत्या वृषगिरिनाथे समाप्लुते तुङ्गे अप्रतिघमज्जनानां हस्तालम्बो मदागसां मृग्यः कृपणजनकल्पलतिका कृतापराधस्य निष्क्रियामाद्या वृषगिरिनाथ दये त्वां विदन्ति संसारतारिणीं विबुधाः वृषगिरिगृहमेधिगुणाः बोधबलैश्वर्य वीर्यशक्तिमुखाः दोष भवेयुरेते यदि नामदये त्वया विना भूताः। सृष्टिसन्ततानाम् अपराधानां निरोधिनीं जगतः पद्मा सहायकरुणे प्रतिसञ्चर केळिमाचरसि अचिदविशिष्टान् प्रलये जन्तूनवलोक्य जात निर्वेदा करणकळेबरयोगम् वितरसि वृषशैलनाथ करुणे त्वं अनुगुणदशार्पितेन श्रीधर करुणे समाहित स्नेह शमयसि तमः प्रजानां शास्त्रमयेन स्थिरप्रदीपेन रूढा वृषशैलपतेः पादे मुखकान्तिपत्रलच्छाया करुणे शुकयसि विनतान् कटाक्षविटपैः करापचेयफलैः नयने वृषाचलेन्दोः तारामैत्रीं दधानया करुणे दृष्टस्त्वयैव जनिमान् अपवर्गम् अकृष्टपच्यमनुभवति। समयोपनतैः तव प्रवाहैः अनुकम्पे कृतसम्प्लवाधरित्री शरणागतसस्यमालिनीयं वृषशैलेश कृषीवलं धिनोति कलशोधति सम्पदो भवत्याः करुणे सन्मतिमन्थ संस्कृतायाः अमृतांशमवैमि दिव्यदेहं मृतसञ्जीवनम् अञ्जनाचलेन्दोः जलधेरिव शीतता दये त्वं वृषशैलाधिपतेः स्वभावभूता प्रलयारभटी नटिलतदीक्षा प्रसभं ग्राहयसि प्रसत्तिलास्यं प्रणत प्रतिकूलमूलगाति प्रतिघः कोऽपि वृषाचलेश्वरस्य कलमेयवसापचाय नित्या करुणे किङ्करतां तवोपचाय। स्थापयाति। अबहिष्कृत निग्रहान्विदन्तः कमलाकान्त गुणान् स्वतन्त्रतादेयेन अविकल्पमनुग्रहं दुहानां भवतीमेव दये भजन्ति सन्तः। कमलानिलयस्त्वया दयालुः करुणे निष्करुणा निरूपणे त्वम् अत एव हि तावकाश्रितानां दुरितानां भवति त्वदेव भीतिः। अतिलङ्घितशासनेषु अभीक्ष्णौ वृषशैलाधिपतिः विजृम्भितोष्मा पुनरेव दये क्षमानिदानैः भवती माद्रियते भवत्यधीनैः। करुणे दुरितेषु मामकेषु प्रतिकारान्तर दुर्जयेषु खिन्नः कवचायितया त्वयैव शार्ङ्गी विजयस्थानमुपाश्रितो वृषाद्रिः मयि तिष्ठति दुष्कृतां प्रधाने मितदोषानितरानि विचिन्वती त्वम् अपराधगणैः अपूर्णकुक्षिः कमलाकान्तदये कथं भवित्री। अहमस्मि अपराधचक्रवर्ती करुणे त्वं च गुणेषु सार्वभौमी विदुषी स्थिति वीदृशीं स्वयं मां वृषशैलेश्वर पादसात् कुरु त्वम्। अशिथिलकरणेऽस्मिन् अक्षतश्वासवृत्तौ वपुषि गमनयोग्ये वासमासादयेयं वृषगिरिकटकेषु व्यञ्जयत्सु प्रतीतैः मधुमथन दये त्वां वारिधारा विशेषैः अविदित निजयोगक्षेममात्मानभिज्ञौ गुणलवरहितं मां गोप्तुकामादये त्वं परवति चतुरैस्ते विभ्रमैः श्रीनिवासे बहुमतिमनपाया विन्दसि श्रीधरण्योः। फलवितरणदक्षौ पक्षपातानभिज्ञौ प्रगुणमनुविधेयौ प्राप्य पद्मासहायौ महति गुणसमाजे मानपूर्वं दये त्वं प्रतिवदसि यथार्हं पाप्मनां मामकानां। अनुभवितुमघौघं नालमाघामि कालः प्रशमयितुमशेषं निष्क्रियाभिः न शक्यं स्वयमिति हृदये त्वं स्वीकृत श्रीनिवास शिथिलित भवभीतिः श्रेयसे जायसे नः। अवतरण विशेषैः आत्मलीलापदेशैः अवमतिमनुकम्पे मन्दचित्तेषु विन्दन् वृषभशिखरिनाथः त्वन्निदेशेन नूनं भजति शरणभाजां भाविनो जन्मभेदान्। परहितमनुकम्पे भावयन्त्यां भवत्या स्थिरमनुपथिहार्दं श्रीनिवासो दधानः। ललितरुचिषु लक्ष्मी भूमिनीलासु नूनं प्रथयति बहुमानं त्वत्प्रतिच्छन्दबुद्ध्या वृषगिरि सविधेषु व्याजतो वासभाज दुरित कलुषितानां दूयमानादये त्वं करणविलयकाले कान्दिशीकस्मृतीनां स्मरयसि बहुनीलं माधवं सावधानाय। दिशि दिशि गतिविद्भिः देशिकैर्नीयमाना स्थिरतरमनुकम्पे स्थानलग्ना गुणैस्त्वं परिगतवृषशैलं पारमारोपयन्ती भवजलधिगतानां पोतपात्री भवित्री परिमितफलसङ्गात् प्राणिनः किं पचानाः। निगमविपणिमध्ये नित्यमुक्तानुषक्तौ प्रसदनमनुकम्पे। प्राप्तवत्या भवत्या वृषगिरिहरिनीलं व्यञ्जितं निर्विशन्ति। त्वयि बहुमतिहीनः श्रीनिवासानुकम्पे जगति गतिमिहान्यां देवी संमन्यते यः स खलु विबुध सिन्धौ सन्निकर्षे वहन्त्यां शमयति मृगतृष्णा वीचिकाभिः पिपासा। आज्ञां ख्यातिं धनम् अनुचरान् आदिराज्यादिकं वा काले दृष्ट्वा कमलवसते रव्यकिञ्चित्कराणि पद्माकान्तं प्रणिहितवतीं पालने अनन्यसाध्ये साराभिज्ञा जगति कृतिनः संश्रयन्ते दये त्वां। प्राजापत्य प्रभृति विभवं प्रेक्ष पर्याय दुःखं जन्माकाङ्क्षं वृषगिरिवने जग्मुषां तस्थुषा आशासानाः कतिचन विभोः त्वत्परिष्वङ्गधन्यैः अङ्गीकारं क्षणमपि दये हार्दतुङ्गैः अपाङ्गैः नाभिपद्मस्फुरणसुभगा नव्यनीलोत्पलाभा क्रीडाशैलं कमपि करुणे वृण्वति वेङ्कटाख्यौ शीता नित्यं प्रसदनवती श्रद्ददाना अवगाह्य दिव्या काचिज्जयति महति दीर्घिका तावकीना यस्मिन् दृष्टे तदितरसुखैः गम्यते गोष्पदत्वम्। सत्यं ज्ञानं त्रिभिः अवधिभिः मुक्तम् आनन्दसिन्धुं त्वत्स्वीकारात्तमिह कृतिनः सूरिवृन्दानुभाव्यम् नित्यापूर्वं निधिमिव दये निर्विशन्ते अञ्जनाद्रौ सारं लब्ध्वा कमपि महतः श्रीनिवासाम्बुराशेः काले काले घनरसवती कालिके वानुकम्पे व्यक्तोन्मेष मृगपतिगिरौ विश्वम् आप्याययन्ति क्षीणोपज्ञं क्षरति भवति शीतलं सद्गुणौघम्। भीमे नित्यं भवजलनिधौ मज्जतां मानवानाम् आलम्बार्थं वृषगिरिपतिः त्वन्निदेशात् प्रयुङ्क्ते प्रज्ञासारं प्रकृतिमहतां मूलभागेन जुष्टम् शाखाभेदैः शुभगम् अनगं शाश्वतं शास्त्रपाणिं विद्वत्सेवा कथकनिकषैः वीतपङ्काशयानां पद्मकान्तः प्रणयति दये दर्पणौ ते स्वशास्त्रौ। लीलादक्षां त्वदनवसरे लालयल् विप्रलिप्सा मायाशास्त्राणि अपि दमयितुं त्वत्प्रपन्न प्रतिपान्। दैवात् प्राप्ते वृषगिरितटौ देहिनि त्वन्निदानात् स्वामिन् पाहीति अवशवचने विन्दति स्वापमल्त्यौ। देवः श्रीमान् दिशति करुणे दृष्टिमिच्छं त्वदीयाम् उद्घातेन श्रुतिपरिषदाम् उत्तरेणाभिमुख्यम्। श्रेयःसूतिं सकृतविदये सम्मतां यः सखीं ते शीतोदाराम् अलभत जनः श्रीनिवासस्य दृष्टिम्। देवादीनाम् अयमनृणता देहवत्त्वेऽपि विन्दन् बन्धान्मुक्तो बलिभिरनगैः पूर्यते तत्प्रयुक्तैः। दिव्यापाङ्गम् दिशसि करुणे येषु सद्देशिकात्मा क्षिप्रं प्राप्ता वृषगिरिपतिं क्षत्रबन्ध्वादयस्ते विश्वाचार्या विधि शिवमुखाः स्वाधिकारोपरुद्धाः। मन्ये माता जडयि वसुते वत्सला मादृशे त्वम्। अतिकृपणोऽपि जन्तुरधिगम्य दये भवतीम् अशिथिल धर्मसेतु पदवीम् रुचिरामचिरात्। अमितमहोर्मिजालमतिलङ्घ्य भवाम्बुनिधिम् भवति वृषाचलेश पदपत्तन नित्यधनी। अभिमुख भावसम्पदभिसम्भविनां भविनाः क्वचिदुपलक्षिता क्वचिदभङ्गुरगूढगतिः। विमल रसावहा वृषगिरीशदये भवती सपदि सरस्वतीव शमयत्यघमप्रदिघो। अपि करुणे जनस्य तरुणेन्दु विभूषणता अपि कमलासनत्वमपि धाम वृषाद्रिपतेः। तरतमतावशेन तनुते ननुते विततिः परहितवर्ष्मणा परिपचेलिम केलिमती। धृतभुवनादये त्रिविधगत्यनुकूलतरा वृषगिरिनाथ पादपरिरम्भवती भवती अविदितवैभवापि सुरसिन्धुरिव तनुते सकृदवगाहमानो अपतापम् अपापमपि निगमसमाश्रिता निखिललोक समृद्धिकरी। भजतघकूलौ उदृजगतिः परितप्तहिता प्रकटितहंसमत्स्य कमटादि अवतारशत विबुध सरिश्रियं वृषगिरीशदये वहसि जगति मितं पच त्वदितरातुदये तरणाय फलनियमोज्जिता भवति सन्तपनाय पुनः त्वमिह निरङ्कुश प्रशकनादि विभूतिमती वितरसि देहिनां निरवधिं वृषशैलनिधिं सकरुण लौकिक प्रभु परिग्रह निग्रहयोः निपाधि चक्र परिवृत्ति परम्परया वृषभमहीदरेश करुणे वितरङ्गयता श्रुतिमित सम्पदि त्वयि कथं भविता विषयः। वृषगिरि कृष्णमेघजनिता जनितापहरा त्वदभिमतिं सुवृष्टिमुपजीव्य निवृत्ततृषः बहुषु जलाशयेषु बहुमानमपोह्य दये न जगति सत्पथं जगति चातकवत् कृतिनः त्वदुदय तूलिकाभिरमुना वृषशैलजुषा स्थिरचरशिल्पिनैव परिकल्पितचित्रधियः यतिपति यामुन प्रभृतयः प्रतिदये जगति हितं ननस्त्वयि भरन्यसनादधिकम् मृदु हृदये दये मृदित कामहिते ये महिते धृत विबुधे बुधेषु विततात्मधुरे मधुरे वृषगिरि सार्वभौमदयिते मयिते महतीं भौगनिधे निधेहि भवमूल हरां नगरी। अकूपारैः एकोदक समयवैतण्डिकजवैः अनिर्वाप्यां क्षिप्रं क्षपयितुम् अविद्याख्य बडबाय कृपे त्वं तत्तादृक्प्रतिमवृषपृथ्वीधरपतिस्वरूप द्वैगुण्य द्विगुण निज बिन्दुः प्रभवसी विवित्सा वेताणि विगम परिशुद्धेऽपि हृदये पटु प्रत्याहार प्रभृति पुटपाक प्रचकिताः नमन्तस्त्वां नारायण शिखरि कूटस्थ करुणे निरुद्धत्वद्रोह नृपतिसुतनीतिर्न जगति अनन्याधीनः सन् भवति परतन्त्रः प्रणमतां कृपे। दृष्टा गणयति न तेषामपकृतिम्। पतिस्त्वत्पारार्थ्यम् प्रतयति दृसक्ष्माधरपतिः व्यवस्था वैयात्यादिति विघटयन्ती विहरसि। अपापत्युः शत्रून् असहनमुनेर्धर्मनिगणौ कृपे काकस्यैकं हितमिति हिनस्ति स्वनयनौ। विलीन स्वातन्त्र्यो वृषगिरिपतिः त्वद्विहृतिभिः। दिशत्येवं देवो जनित सुगतिं दण्डनगतिम्। निषादानां नेता कपिकुलपतिः कपिशबरी कुचेलः कुब्जाः सा व्रजयुवतयो माल्यकृदिति। अमीषां निम्नत्वं वृषगिरिपतेः उन्नतिमपि प्रभूतैः श्रोतोभिः प्रसभमनुकम्पे समयसि। त्वया दृष्टस्तुष्टिं भजति परमेष्ठी निजपदे वहन् मूर्तिरष्टौ विहरति मृडानि परिवृढः। बिभर्ति स्वराज्यं वृषशिखरिशृङ्गारि करुणे सुनासीरो देवासुरसमरनासीरसुभटः। दये दुग्धोदन्वद्व्यतियुतसुधा सिन्धुनयतः त्वदाश्लेषान्नित्यं जनितमृतसञ्जीवनदशा स्वदन्ते दान्तेभ्यः श्रुतिवदनकर्पूरगुलिकाः विशृण्वन्तश्चित्तं वृषशिखरि विश्वम्भरगुणाः। जगज्जन्मस्थेम प्रलयरचना केळिरसिको विमुक्त्येकद्वारं विघटितकवाटं प्रणयिना इति त्वय्यायत्तं द्वितयमुपधीकृत्य करुणे विशुद्धानां वाचां वृषशिखरिनाथः स्तुतिपदम् कलिक्षोभोन्मीलत्क्षितिकलुष कूलङ्कषजमैः अनुच्छेदैरेतैरवटतटवैषम्यरहितैः प्रवाहैस्ते पद्मा सहचरपरिष्कारिणी कृपे विकल्पन्ते नल्पा वृषशिखरिणो निर्जरगणाः। खिलं चेतो वृत्तेः किमिदमिति विस्मेरभुवनम् कृपे सिंहक्ष्माभृत्कृतमुखचमत्कारकरणो भरन्यासच्छन्न प्रबलवृजिन प्राभृतभृताया प्रतिप्रस्थानं ते श्रुतिनगर शृङ्गाटक जुषका। त्रिविधचिदचित्सत्तास्थेम प्रवृत्ति नियामिका वृषगिरि विभोरिच्छा सा त्वं परैः अपराहता कृपणभरभृत्किं कुर्वाण प्रभूतगुणान्तरा वहसि करुणे वैचक्षण्यं मदीक्षणसाहसे वृषगिरिपतेर्हृद्या विश्वावतारसहायिनी क्षपितनिखिलावद्या देवी क्षमादिनिषेविता भुवनजननी पुंसां भोगापवर्ग विधायिनी वितमसि पदे व्यक्तिं नित्यां बिभर्षिदये स्वयं स्वयमुदयिनः सिद्धाद्याविष्कृताश्च शुभालयाः विविध विभव व्यूहवासाः परं च पदं विभोः वृषगिरिमुखेष्वेतेष्विच्छावधि प्रतिलब्धये दृढविनिहिता निःश्रेणिस्त्वं दये निजपर्वभिः। हितमिति जगद्दृष्ट्या क्लुप्तैः अक्लुप्तफलान्तरैः अमतिविहितैः अन्यैर्धन्वायितैश्च यदृच्छया परिणत बहुच्छद्मा पद्मा सहाय दये स्वयं प्रदिशसि निजाभिप्रेतौ नः प्रशाम्यदपत्रपा अतिविधि शिवैः ऐश्वर्यात्मानुभूतिरसैर्जनान् अहृदयमिहोपच्चद्यैषामसङ्गदशार्थिनी तृषितजनता तीर्थस्नानक्रम क्षपितैन सा वितरसि दये वेतातङ्क वृषाद्रिपदेः पदं वृषगिरि सुधा सिन्धौ जन्तुर्दये निहितस्त्वया भवभयपरितापच्चित्यैः भजन्नगमर्षणं मुषितकलुषो मुक्तेः अग्रेसरैः अभिपूर्यते स्वयमुपनतैः स्वात्मानन्द प्रभृत्यनुबन्धिभिः। अनितरजुषामन्तर्मूलेऽप्यपाय परिप्लवे कृतविदनघा विच्छिद्य येषां कृपेयमवश्यता प्रपदनफलप्रत्यादेशप्रसङ्गविवर्जितम् प्रतिविधिमुपादस्से सार्धं वृषाद्रिहितैषिणा क्षणविलयिनां शास्त्रार्थानां फलाय निवेशिते सुरपितृगणे निर्वेशात् प्रागपि प्रलयं गते अधिगत वृषक्ष्माभृन्नाथाम् अकालवशं वदां प्रतिभुवमिह व्याचक्युस्त्वां कृपे निरुपप्लवा त्वदुपसदनादद्यश्वो वा महाप्रलयेऽपि वा वितरति निजं पादाम्भोजं वृषाचलशेखरः तदिह करुणे तत्तत्क्रीडातरङ्गपरम्परातर तमतया दुष्टायास्ते दुरत्ययतां विदुः। प्रणिहितधियां त्वत्सम्पृक्ते वृषाद्रिशिखामणौ प्रसृमरसुधाधाराकारा प्रसीदति भावना। दृढमिति दये दत्तास्वादं विमुक्तिबलाहकम् निभृतगरुतो निध्यायन्ति स्थिराशय चातकाः। कृपे विगतवेलया कृतसमग्रपोषैस्त्वया कलिज्वलनदुर्गते जगति कालमेघायितम् वृषक्षितिधरादिषु स्थितिपदेषु सानुप्लवैः वृषाद्रिपतिविग्रहैर्व्यपगताखिलावग्रहैः प्रसूय विविधं जगत् तदभिवृद्धये त्वं दये समीक्षण विचिन्तन प्रभृतिभिः स्वयं तादृशैः विचित्रगुणचित्रिताया विविधदोष वैदेशिकी वृषाचलपते स्तनुं विशसि मत्स्य कूर्मादिका। युगान्तसमयोचितं भजति योगनिद्रारसम् वृषक्षितिभृदीश्वरे विहरणक्रमाज्जाग्रति उदीर्णचतुर्नवी कदनवेदिनीं मेदिनीं समुद्धृतवती दये त्वदभिजुष्टया दंष्ट्रया सटापटलभीषणे सरभसाट्टहासोद्भटे स्फुरत्कृति परिस्फुरद्भ्रुकुटिकेऽपि वक्त्रे कृते दये वृषगिरीशितुर्दनुजडिम्बदत्तस्तना सरोजसदृशा दृशा समुदिता कृतिर्दृश्यसे। प्रसक्तमधुना विधिप्रणिहितैः सपर्योदकैः समस्तदुरितच्छिदा निगमगन्धिना त्वं दये अशेषमविशेषतः त्रिजगदञ्जनाद्रीशितुः चराचरमचीकरश्चरणपङ्कजेनाङ्कितम् परश्वत तपोधन प्रधन सत्क्रतुपाकृतक्षितीश्वर पशुक्षरत्क्षतजकुङ्कुमस्थासकैः वृषाचलदयाळुना ननु विहर्तुमालिप्यथाः निधाय हृदये दये निहतरक्षितानां हितम् कृपे कृते जगद्धिते कृपणजन्तु चिन्तामणे रमा सहचरं क्षितौ रघुदुरीणद्यन्त्या त्वया व्यभज्यत सरित्पतिः सकृदवेषणात् तत्क्षणात् प्रकृष्ट बहुपातक प्रशम हेतुना सेतुना। कृपे पर्वतस्त्वया वृषगिरीशितुः क्रीडितम्। जगद्धितमशेषतः तदिदमित्थमर्थाप्यते। मदच्छलपरिच्युत प्रणतदुष्कृतप्रेक्षितैः हतः प्रबलदानवैः हलधरस्य हेलाशतैः। प्रभूत विबुध द्विषद्भरण किन्न विश्वम्बराभरापनयनच्चलात् त्वमवतार्य लक्ष्मीधरम् निराकृतवती दये निगमसौध दीपश्रिया विपश्चिद विगीतया जगति गीतयान्धं तमः वृषाद्रिहयसादिनः प्रबलदोर्मरुत्प्रेङ्खितः त्विषा स्फुटतटिद्गुणः त्वदवसेकसंस्कारवान् करिष्यति दये कलिप्रबलघर्म निर्मूलनः पुनः कृतः युगाङ्कुरं भुवि कृपाण धाराधरः। विश्वोपकारमिति नाम सदा दुहानाम् अद्यापि देवि भवतीमवधीरयन्तौ नाथे निवेशय वृषाद्रिपदौ दये त्वं न्यस्तस्वरक्षणभरं त्वयि मां त्वयैव नैसर्गिकेण तरसा करुणे नियुक्ता निम्नेतरेऽपि मयि ते विततिर्यदि स्यात् विस्मापयेद्वृषगिरीश्वरमप्यवार्य वेलादिलङ्घनदशेव महाम्बुराशेः विज्ञातशासन गतिर्विपरीतवृत्त्या वृत्रादिभिः परिचितां पदवीं भजामि एवं विधे वृषगिरीशदये मयि त्वं दीने विभोः शमय दण्डधरत्वलीला। मा साहसोक्तिघनकञ्चुकवञ्चितान्यः पश्यत्सु तेषु विदधां यति साहसानि पद्मासहाय करुणे नरुणत्सि किं त्वं घोरं कुलिङ्गशकुनेरिव चेष्टितं मे विक्षेपमर्हसि दये विफलायितेऽपि व्याजौ विभाव्य वृषशैलपतेर्विकारौ स्वाधीनसत्त्वसरणिः स्वयमत्र जन्तौ द्राघीयसि दृढतरा गुणवागुरा त्वं सन्तन्यमानमपराधगणं विचिन्त्य त्रस्यामि हन्त भवतीं च विभावयामि अह्नाय मे वृषगिरीशदये जहिमाम् आशीविषग्रहणकेळिनिभाम् अवस्था। औत्सुक्यपूर्वमुपहृत्य महापराधान् मातः प्रसादयितुमिच्छति मे मनस्त्वा आलिह्यतान्निरवशेषमलब्धतृप्तिः। तं यस्य हो वृषगिरीशधृतादये त्वं जह्याते वृषाचलपतिः प्रतिघेऽपि नत्वा घर्मोपतप्त इव शीतलतामुदन्वान् सा मामरुन्तुदाभरन्यसनानुवृत्तिः तद्वीक्षणैः स्पृशदये तव केळिपद्मैः दृष्टेऽपि दुर्बलधियं दमनेऽपि दृप्तं स्नात्वापि धूलिरसिकं भजनेऽपि भीमम् बद्ध्वा गृहाण वृषशैलपतेर्दये मां त्वद्वारणौ स्वयमनुग्रहशृङ्खलाभिः नातः परं किमपि मे त्वयि नाथनीयं मातर्दये मयि कुरुष्व तथा प्रसादं बद्धादरो वृषगिरिप्रणयी यथासौ मुक्तानुभूतिमिह दास्यति मे मुकुन्दः। निस्सीमवैभवजुषां मिषतां गुणानां स्तोतुर्दये वृषगिरीश गुणेश्वरीं त्वां तैरेव नूनमवशैः अभिनन्दितं मे सत्यापितं तव बलादकुतो भयत्वम् अद्यापि तत् वृषगिरीशदये भवत्याम् आरम्भमात्रमनिदौ प्रथमस्तुतीनां सन्दर्शितस्वपरनिर्वहणा सहेताः मन्दस्य साहसमिदं त्वयि वन्दिनो मे प्रायोदये त्वदनुभावमहाम्बुराशौ प्राचेतस प्रभृतयोऽपि परं तटस्थाः तत्र अवतीर्णौ अतलस्पृशम् आप्लुतं मां पद्मापतेः प्रहसनोचित माद्रियेता। वेदान्तदेशिकपदे विनिवेश्य बालं देवोदयाशतकमेतदवादयन्मां वैहारिकेण विधिना समये गृहीतं वीणाविशेषमिव वेङ्कटशैलनाथः अनवधिमधिकृत्य श्रीनिवासानुकम्पाम् अवितथ विषयत्वाद् विश्वमं व्रीडयन्ति विविध कुशलनीवि वेङ्कटेश प्रसूताय स्तुतिरियमनवद्या शोभते सत्त्वभाजां शतकमिदमुदारं सम्यगप्यस्य मानान् वृषगिरिमधिरुह्य व्यक्तमालोकयन्ति अनितरशरणानाम् आधिराज्येऽभिषिञ्चेत् शमित विमतपक्षा शार्ङ्गधन्वानुकम्पा। विश्वानुग्रहमातरं व्यतिषजत्स्वर्गापवर्गां सुधा सदृचिमिति वेङ्कटेश्वर कविर्भक्त्या दयामस्तु पद्यानां इह यद्विधेय भगवत्सङ्कल्प कल्पद्रुमात् झञ्झामारुतदूतचूतनयतः साम्पातिकोऽयं क्रमः। कामं सन्तु मिथः करम्बित गुणावद्यानि पद्यानि नः। कस्यास्मिन् शतके सदम्बुकथके दोषश्रुतिं क्षाम्यतिः। निष्प्रत्यूह वृषाद्रिनिर्झरझरत्कारच्छलयेन उच्चलन् दीनालम्बन दिव्यदम्पतिदया कल्लोल कोलाहलः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्त गुरवे नमः।